नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे सप्तमः पाठः। जनवरी मासस्य 27 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। वैयाकरणभूषणसारे धात्वर्थप्रकरणस्य अध्ययनम् आरब्धम्। तत्वर धात्वर्थविषये शाब्दबोधविषये च व्याकरण मीमांसा न्यायदर्शनानां प्रधानसिद्धान्ताः अस्माभिः अवगताः। यथा वैयाकरणैः फलव्यापारौ धात्वर्थः कर्तृकर्म संख्याकालाः तिङर्थाः इति स्वीक्रियते, तथा च व्यापारमुख्यविशेष्यकः शाब्दबोधः अङ्गीक्रियते। फलस्य कालस्य कर्तुश्च व्यापारे विशेषणत्वेन अन्वयः, संख्यायाः कर्तरि अन्वयः इति शाब्दबोधस्य क्रमः। मीमांसकास्तु फलमात्रं धात्वर्थः भावना संख्याकालश्च तिङर्थः इति मन्वते। तन्मते कर्तुः शब्दात् वाच्यत्वेन प्रतीतिः नास्ति। भावनायां तिङा भावनायाम् उक्तायां तया भावनया आक्षेपात् लक्षणया वा कर्तुः प्रतीतिः इति तेषां मतम्। परस्पर अन्वयस्तु समानः। फलं कालः कर्ता भावनायाम् अन्वेति, संख्या कर्तरि, भावना मुख्यविशेष्यकः शाब्दबोधः मीमांसकसिद्धान्तः। नैयायिकास्तु फलव्यापारौ धात्वर्थः कृतिः चेतनानिष्ठः व्यापारः कृतिः, कृतिः संख्याकालश्च तिङर्थः, कर्ता तु प्रथमान्तपदस्य अर्थः इति सिद्धान्तयन्ति। तन्मते प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः कृतिः संख्या च कर्तरि अन्वेति, कालः व्यापारश्च कृतौ, फलं व्यापारे इति शाब्दबोधक्रमः। अयं भूमिकारूपम्, इदं भूमिकारूपं, भूमिकारूपेणैव सिद्धान्तः अस्माभिः अवगतः। साक्षात् ग्रन्थे किमुच्यते? फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः, फलेत् प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति मूलकारिका। एतत् सर्वदा स्मर्तव्यं। भूषणसारः व्याख्यानग्रन्थः। भट्टोजीदीक्षितानां वैयाकरणमतोन्मज्जनकारिकाः सन्ति। यासु कारिकासु भट्टोजीदीक्षिताः प्रमुखान् व्याकरणसिद्धान्तान् श्लोकरूपेण निबध्नन्ति। तेषां श्लोकानां व्याख्यारूपेण कौण्डभट्टः भूषणसाराख्यं ग्रन्थं विरचय्य तत्र दर्शनान्तरीयपूर्वपक्षाणां निरासपूर्वकं वैयाकरणसिद्धान्तान् प्रतिष्ठापयति। तत्र कारिका अस्ति फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति। धातुरिति अत्र स्मृतः इति वचनविपरिणामेनान्वयः फलं विक्लित्यादि। फलव्यापारयोर्धातुः स्मृतः, आश्रये तिङस्मृताः इति श्लोकस्य प्रथमार्धः। धातुः फलव्यापारयोः वाचकत्वेन स्मृतः, एवं तिङः आश्रयस्य वाचकत्वेन स्मृताः। तत्र फलं नाम किम् इति चेत् फलं विक्लित्यादि, पारिभाषिकं फलं, न तु उद्देश्यं प्रयोजनं वा अत्र विवक्ष्यते। तद्धात्वर्थविशेषणत्वे सति तद्धात्वर्थत्वम् अथवा तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थत्वम् इति फलस्य लक्षणं। तादृशं विक्लित्यादिकं फलम् अत्र फलशब्देन उच्यते। व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना क्रिया। व्यापारः नाम क्रिया, भावना इत्येतत् सर्वं वैयाकरणैः समानार्थकत्वेन उपयुज्यते। व्यापारः, कृतिः, भावना, क्रिया इति सर्वमपि समानं। सर्वोऽपि व्यापारशब्देनैव
उच्यते अस्माभिः। सा च साध्यत्वेन अभिधीयमाना क्रिया। क्रिया एव व्यापारः। क्रिया नाम का इत्यत्र वाक्यपदीये कारिका अस्ति। यावत् सिद्धम् असिद्धं वा साध्यत्वेन अभिधीयते आश्रितक्रमरूपत्वात् सा क्रियेत्यभिधीयते। यावत् सिद्धं वा असिद्धं वा फलं निर्वृत्तं वा भवतु, यथा भूतकालिकक्रियायां फलं सिद्धं भवति, वर्तमानकालिकक्रियायां भविष्यत्कालिकक्रियायां च फलम् असिद्धं भवति। तद् यथा वा भवतु, यस्मिन्नपि काले वा भवतु, साध्यत्वेन यत्र अभिधीयते आश्रितक्रमरूपत्वात् क्रमशः अवयवानाम् उत्पत्तिः क्रमिकोत्पत्तिः यत्र भवति सा क्रिया इति नाम। तत्र साध्यत्वं नाम किम् इति अग्रे ग्रन्थे एव उच्यते। क्षम्यताम्, साध्यं क्रिया इति अभिधीयते चेत् तर्हि तिङन्तस्य क्रिया इति अभिधानं वा? तिङन्तं न, एतत्तु स्मर्तव्यं। क्रियापदार्थः तिङन्तं तु पदम्। तिङन्तम् एकं पदमस्ति, पच पचति इति एकं पदं। तस्मात् पदात् बहवः अर्थाः उच्यन्ते, न केवलं व्यापारः। तत्र फलं विक्लितिरूपं फलम् उच्यते, तदनुकूलः व्यापारः अथवा क्रिया उच्यते, कर्ता कर्म कर्ता संख्या कालः इत्येवं पञ्च अर्थाः तेन पदेन उच्यन्ते। तत्र कश्चन फलम् इति कश्चन पदार्थः। तत् किं? फलं नाम विक्लित्यादि धात्वर्थजन्यत्वे सति तद्धात्वर्थत्वं फलत्वं तादृशं यत्र अस्ति तत् फलं। फलं पदार्थः, धातुना फलम् उच्यते। So the dhatu is a word which expresses the meaning of phala. It also expresses a meaning called vyapara. Kim vyaparaha nama kaha ityukte vyaparaha nama kriya. So that is action. Sadhyatvena uchyamana kriya. Satyam tadeva. Sadhyakriya siddhakriya iti kriyayaha eva dvaividhyam. Yat नावगतः प्रश्नः। ತಿಂಗಂತದಿಂದ ಸಾಧ್ಯಕ್ರಿಯೆ ಹೇಳಲ್ಪಡುತ್ತದೆ. ತಿಂಗಂತ ಇದ್ರೆ ಅದರಿಂದ ಸಾಧ್ಯಕ್ರಿಯೆ ಗೊತ್ತಾಗುತ್ತೆ. तिङन्तेन अभिधीयते, किन्तु अत्र केन अभिधीयते इति नोच्यते। क्रियानामका इत्येव उच्यते। क्रियायाः वाचकः कः इति अनया कारिकया न ज्ञायते। केवलं क्रियायाः स्वरूपं निर्णेतुम् इयं कारिका। सा क्रिया धातुना अभिधीयते इति अस्माकं सिद्धान्तः अग्रे उच्यते। किन्तु क्रियानामका सर्वत्र साध्यं, दट् विच् इस् जनरेटेड्, दट् द्रव्यं क्रिया इत्यनयोः अयमेव भेदः। द्रव्यं सर्वदा सिद्धं भवति, क्रिया साध्या भवति। साध्यत्वं नाम किम् इति अग्रे उच्यते। न च साध्यत्वेन अभिधाने मानाभावः। एषा क्रिया व्यापारः अथवा क्रिया धातुना साध्यत्वेन रूपेण उच्यते इत्यत्र किं प्रमाणम्? पचति पाकः, करोति कृतिः इत्यादौ धात्वर्थावगम अविशेषेऽपि क्रियान्तर आकांक्षा अनाकांक्षयोः दर्शनस्यैव मानत्वात्। समान धातोः तिङन्तरूपमपि निष्पाद्यते, कृदन्तरूपमपि निष्पाद्यते। यथा पच इति धातोः पचति इति तिङन्तं, पाकः इति कृदन्तं। भावार्थके घञ् प्रत्यये निष्पन्नः शब्दः। एवं करोति कृतिः, अत्र धातुः समानः, तथापि भेदः अस्ति। क्रियान्तर आकांक्षा अनाकांक्षा। कः भेदः इति चेत् यत्र पचति इत्युच्यते तत्र द्रव्यविषयिणी आकांक्षा उत्पद्यते। कः पचति, किं पचति इत्यादि। यत्र तु पाकः इत्युच्यते तत्र पाकः भवति अथवा भविष्यति इति क्रियाविषयिणी आकांक्षा उत्पद्यते। यत्र क्रियान्तर आकांक्षा भवति सा क्रिया सिद्धक्रिया इत्युच्यते। तस्य अभिधानं, सिद्धक्रियायाः अभिधानं कृदन्तरूपैः भवति। यत्र क्रियान्तरस्य आकांक्षा नोदेति तादृशी क्रिया साध्यक्रिया इत्युच्यते। तिङन्तैः साध्यक्रियायाः अभिधानं भवति।
तथा च क्रियान्तराकाङ्क्षा अनुत्थापकता अवच्छेदकत्वं साध्यत्वम्। अतः साध्यत्वं नाम किं? यत्र क्रियान्तरस्य आकाङ्क्षा नोदेति, क्रिया स्वयं पूर्णा. So the meaning of action is complete by itself. It does not require another action to complete its meaning. तादृशी क्रिया साध्यक्रिया इत्युच्यते. तद्रूपवत्वम् असत्वभूतत्वम्. तद् नाम साध्यं, साध्यरूपवत्वं यस्यां यत्र साध्यरूपवत्वम् अस्ति तदेव असत्वभूतत्वम् इत्युच्यते. अतः क्रिया सर्वदा, एतादृशी क्रिया सर्वदा असत्वभूता, साध्यक्रिया असत्वभूता. अत एव असत्वभूतो भावश्च तिङ्पदैरभिधीयते इति वाक्यपदीयम् इति द्रष्टव्यम्. असत्वभूतः भावः, भावः नाम व्यापारः अथवा क्रिया. सा क्रिया कदाचित् सत्वभूता भवति, कदाचित् असत्वभूता. तिङ्पदैः नाम धातुभिः असत्वभूतः भावः, असत्वभूता क्रिया अभिधीयते इति वाक्यपदीयम्. कृदन्तैस्तु सत्वभूतः भावः द्रव्यरूपेण, यद्यपि क्रिया तथापि द्रव्यरूपेण अभिधीयते. अत एव कृदभिहितो भावो द्रव्यवत् प्रकाशते इति भाष्यम्. यत्र पाकः इत्युच्यते, यद्यपि सा क्रिया तथापि तेन द्रव्यमेव प्राधान्येन ज्ञायते, न तु क्रिया. पाकः इत्यत्र द्रव्यस्यैव प्राधान्यं, पचति इत्यत्र तु क्रियायाः प्राधान्यम्. अयञ्च व्यापारः इति व्यापारस्य स्वरूपमुक्तम्. आदौ फलस्य स्वरूपमुक्तम्, अग्रे व्यापारस्य स्वरूपमुक्तम्. किं नाम, को नाम व्यापारः? साध्यत्वेन अभिधीयमाना क्रिया एव व्यापारशब्देन व्यवह्रियते. स च व्यापारः कीदृशः? एकः वा अनेकः वा इति चेत् अनेकः. सर्वदा क्रिया, यद्यपि क्रिया एका इति व्यवह्रियते, तथापि सर्वासु क्रियासु अवान्तरक्रियाः भवन्ति. तदेव क्रियायाः लक्षणम्. आश्रितक्रमरूपत्वं, क्रमशः अवयवानाम् उत्पत्तिः यत्र भवति सा एव क्रिया इत्युच्यते. अतः सर्वत्र क्रियायाम् अवान्तरक्रियाः भवन्त्येव. अयञ्च व्यापारः भूत्कारत्व अधःसन्तापनत्व यत्नत्वादि तत्तद्रूपेण वाच्यः. व्यापारः तत्तद्रूपेण वाच्यः. यद्यपि एकः व्यापारः इति स्वीक्रियते, तथापि व्यापारस्य समुदायत्वेन वाच्यत्वं न, अपि तु तत्तत् क्रियारूपत्वेन. यस्मिन् समये या क्रिया, इदानीं यः माता यदा पचति तदा यदि चुल्याः ज्वालने निरता अस्ति तर्हि सः व्यापारः पचधातुना बोध्यते. यदि स्थालिकायां तण्डुलं स्थापयति तर्हि सः व्यापारः पचधातुना बोध्यते. यदि दर्व्या सञ्चालनं करोति तर्हि सः व्यापारः पचधातुना बोध्यते इति यस्मिन् समये यः व्यापारः वक्तृबुद्धिस्थः विवक्षितः सः व्यापारः तेन धातुना बोध्यते. पचति इत्यादौ तत्तत्प्रकारकबोधस्य अनुभवसिद्धत्वात्. एतत्तु सर्वैः अवगम्यते एव. यस्यां दशायां वा भवतु पचति इत्येव प्रयोगः भवति, किन्तु का क्रिया इति तु ज्ञायत एव. अवान्तरक्रियाज्ञानमपि भवति. न च नानार्थतापत्तिः. एवं च एकेनैव पचधातुना कदाचित् फुत्कारः वाच्यते, कदाचित् अधःसन्तापनं, कदाचित् प्रज्वालनम् इति चेत् नानार्थत्वम् अस्ति वा इति प्रश्नः. यथा हरिः इति एकः शब्दः कदाचित् विष्णुं बोधयति, कदाचित् सिंहं बोधयति, कदाचित् वानरं बोधयति. एवम् एकः पचधातुः भिन्नेषु कालेषु भिन्नान् अर्थान् बोधयति इत्यतः नानार्थकत्वम् अस्ति वा इति प्रश्नः. नास्ति इति उत्तरं. न च नानार्थतापत्तिः. कुतः? तदादिन्यायेन. तदादीनां सर्वनामशब्दानां प्रयोगे वस्तुतः तेषां स्वीयः अर्थः नास्ति. यदा सः अश्वः इत्युच्यते तदा तच्छब्देन अश्वः उच्यते. यदि तत् पुस्तकम् इत्युच्यते तर्हि तच्छब्देन पुस्तकम् उच्यते. यदि सः वृक्षः इत्युच्यते तदा तच्छब्देन वृक्षः उच्यते. अतः समभिहृतपदस्य अर्थानुगुणं तच्छब्दस्य भिन्नाः अर्थाः, किन्तु तेन तद् इत्येषः नानार्थकः इति नोच्यते. किमर्थं? शक्यतावच्छेदकानां बहुत्वेपि. शक्यतावच्छेदकं नाम पदस्य अर्थः एव शक्यः इत्युच्यते. शक्तिः
लक्षणा व्यञ्जना इति वृत्तिः कथं पदात् पदार्थः पदात् पदस्य अर्थः कथं ज्ञायते इत्यत्र वृत्तित्रयं सामान्यतः अङ्गीक्रियते. How does a word express its meaning? So there are three ways in which it expresses and they are termed as Shakti, Lakshana and Vyanjana. यत्र साक्षात् पदेन कश्चित् अर्थः बोध्यते यथा अश्वः इत्यनेन कश्चित् पदार्थः अस्माभिः ज्ञायते. So the moment we say ashva, there is a meaning, a padartha which is associated with that word. Okay, that is what we call the shakyartha. So the pada is called shaktam padam, arthaha shakyah, vrittihi shaktihi. So these three are related words. Shakti is the sambandha, pada padarthayo sambandhaha shaktihi, tatra padam shaktam, arthascha shakyah. Shakyata na shakyatavachedakam nama sahadharmah, the attribute which identifies the shakyartha. Yatha ashvatvam, ashve ashvatvam shakyatavachedakam ityuchyate. Idanim tachabdasya भिन्नेषु पदेषु समभिव्याहृतेषु भिन्नाः अर्थाः प्रतीयन्ते. अतः शक्यतावच्छेदकाः बहवः. कदाचित् अश्वत्वं शक्यतावच्छेदकं भवति, कदाचित् वृक्षत्वं भवति, कदाचित् पुस्तकत्वं भवति. तथापि बुद्धिविशेषादेः अनुगमकस्य सत्वात् बुद्धिविशेषस्य बलेन तत्र सर्वत्रापि एकेन तच्छब्देन सः अर्थः प्रतीयते. अतः बुद्धिविशेषः अनुगमकः. तत्तु एकः बुद्धिविशेषः एकः इति कारणेन तच्छब्दस्यापि एक एव अर्थः इति अस्माभिः गम्यते. अतः तच्छब्दस्य नानार्थकत्वं नास्ति. तथैव अत्रापि पच् इत्यादिभिः धातुभिः भिन्नेषु कालेषु भिन्नाः अवान्तरक्रियाः यद्यपि बोध्यन्ते तथापि अनुगमकस्य बुद्धिविशेषस्य ऐक्यमादाय सः व्यापारः एकः इत्येव अस्माभिः व्यवह्रियते, न तु तस्य नानार्थत्वम्. आख्याते क्रियैकत्वव्यवस्था अपि अवच्छेदक बुद्धिविशेष ऐक्यम्. अवच्छेदकः यः बुद्धिविशेषः तस्य ऐक्यं सः एकः इति कारणेन तत्र क्रियैकत्वव्यवस्था. भाष्ये आख्यातेन एका क्रिया प्रत्याय्यते इत्युच्यते. आख्यातं तिङन्तेन अथवा धातुना एका क्रिया उच्यते. तत्र कथम् एका क्रिया? वस्तुतस्तु सर्वा अपि क्रियान् बहूनां क्रियाणां समूहः एव. तथापि बुद्धिविशेषस्य ऐक्यं स्वीकृत्य क्रियायामपि एकत्वव्यवहारः अस्माभिः क्रियते. अत एव वाक्यपदीये उच्यते गुणभूतैः अवयवैः समूहः क्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते. वस्तुतः क्रिया इत्युक्ते किं? समूहः. केषां समूहः? क्रमजन्मनां समूहः. यत्र अवयवानां क्रमशः उत्पत्तिः न कदापि युगपत् अवान्तरक्रियाद्वयं दृश्यते. एकस्याः क्रियायाः अनन्तरमेव अन्या क्रिया अवान्तरक्रिया भवति. क्रमजन्मनां समूहः गुणभूतैः अवयवैः, किन्तु तत्र अवयवाः गुणभूताः अर्थात् अप्रधानाः, समूहस्यैव प्राधान्यं. बुद्ध्या प्रकल्पित अभेदः, यद्यपि सर्वाः अवान्तरक्रियाः भिन्नाः तत्रापि बुद्ध्या तेषां सर्वेषाम् अभेदः प्रकल्प्यते. अर्थात् एका क्रिया इति अभिज्ञानं भवति, सा एव क्रिया इति व्यवह्रियते इति वाक्यपदीये. एवञ्च व्यापारस्य स्वरूपम् अपि उक्तं. व्यापारः नाम साध्यत्वेन अभिधीयमाना क्रिया. क्रिया द्विविधा, सिद्धक्रिया साध्यक्रिया. यत्र क्रियान्तराकाङ्क्षा उदेति सा सिद्धक्रिया, क्रियान्तराकाङ्क्षा यत्र नास्ति सा साध्यक्रिया. साध्यक्रिया एव धातुना अभिधीयते. सा च क्रिया एका न, किन्तु बहूनां क्रमजन्मनां समूहः. तत्तत्काले तस्य अवान्तरव्यापारस्य वाच्यत्वं भवति, तथापि नानार्थकत्वं नास्ति. बुद्ध्या अभेदः तत्र प्रकल्प्यते इति व्यापारस्य लक्षणम्. एनी क्वेश्चन्स्? सन्देहः अस्ति वा? एतत् सर्वं गतवर्गे दृष्टम्. अग्रे गच्छामः. धात्वर्थं निरूप्य तिङर्थम् आह. एतावत् पर्यन्तमपि
फलव्यापारयोर्धातुः इत्यस्य व्याख्यानं। धातुः फलस्य व्यापारस्य च वाचकः भवति। तत्र फलं नाम किं, व्यापारश्च कः इति ज्ञातम्। एवं धात्वर्थं निरूप्य तिङर्थम् आह। अग्रे कारिकायां किमस्ति, आश्रये तु तिङस्मृताः इति तिङ् प्रत्ययानाम् अर्थः उच्यते। तद्वदति आश्रये तु इति। तिङः तु आश्रये स्मृताः इति अन्वयः। कथं स्मृताः, वाचकत्वेन। आश्रयस्य अन्वय वाचकः तिङ् प्रत्ययः इत्यर्थः। फलाश्रये व्यापाराश्रये च इत्यर्थः। कस्य आश्रयः इति प्रश्नः भवति। आश्रयः सर्वदा आधेयसाकाङ्क्षः। सो आधारः आधेयः, so the substratum and something which is located on it, so they are परस्पर सम्बन्धि शब्दाः। अतः यदा आश्रयः इत्युच्यते कस्य आश्रयः इति अपेक्ष्यते, आकाङ्क्षा उदेति। तत्र तु प्रत्यासत्या, प्रत्यासत्तिः बिकास् ऑफ प्रकृत। किं प्रकृतमत्र, फलव्यापारयोर्धातुः इत्यत्र फलं व्यापारश्च प्रकृतम्। अतः प्रत्यासत्या फलव्यापारयोः आश्रये इति अन्वयः भवति। अत एव फलाश्रये व्यापाराश्रये च इत्यर्थः। फलाश्रये व्यापाराश्रये च तिङः वाचकत्वेन स्मृताः। फलाश्रयः किं, कर्म। फलस्य आश्रयः सर्वदा कर्म। यथा पच धातौ विक्लित्तिः फलं, विक्लित्तिः कुत्र भवति, तण्डुलेषु भवति अथवा शाकेषु भवति। यत् पच्यते तत्र भवति, अतः तण्डुलः कर्म अथवा शाकं कर्म। व्यापाराश्रयः कर्ता। विक्लित्यनुकूलः यः व्यापारः भूत्कारादि तदाश्रयः कर्ता, यथा चैत्रः वा माता वा कश्चित्। एवं कर्ता कर्म च तिङर्थः इति सिद्धान्तस्य द्वितीयः भागः। तत्र फलव्यापारयोः धातुलभ्यत्वात् न तिङः तदंशे शक्तिः अन्यलभ्यत्वात्। फलाश्रये व्यापाराश्रये च तिङः शक्तिः इत्युक्तम्। तर्हि तिङ् प्रत्ययः कस्य वाचकः, फलाश्रयस्य वाचकः इति वक्तव्यं वा केवलस्य आश्रयस्य वाचकः इति वक्तव्यं वा इति प्रश्नः। तत्र केवलस्य आश्रयस्य इत्येव उत्तरं। किमर्थम्, कर्ता अथवा कर्म। यदि फलस्य आश्रयः तर्हि कर्म, यदि व्यापारस्य आश्रयः तर्हि कर्ता। आश्रयस्य वाचकः इत्येव सिद्धान्तः। यतः फलांशः धातुना उच्यते। तत्र फलाश्रयः इत्यत्र अंशद्वयमस्ति। एकं फलं, तस्य आश्रयः। तत्र फलं धातुना उच्यते, आश्रयमात्रं तिङा उच्यते। तत्र फलव्यापारयोः धातुलभ्यत्वात् न तिङः तदंशे, नाम फलांशे वा व्यापारांशे वा तिङः शक्तिः नास्ति। किमर्थम्, अनन्यलभ्यः शब्दार्थः इति न्यायः। शब्दस्य कः अर्थः, यः अन्येन केनापि नोच्यते स एव तस्य शब्दस्य अर्थः इति न्यायः अस्ति। अनन्यलभ्यः शब्दार्थः, अस्य शब्दस्य अयमर्थः इति कथं ज्ञायते, अन्येन केनापि शब्देन सः अर्थः न बुध्यते चेत् अस्य शब्दस्य अयमर्थः। अत्र फलम् इति अर्थः धातुना लभ्यते, व्यापारः इत्यर्थः अपि धातुना लभ्यते। अतः केवलम् आश्रयः इत्यर्थः एव तिङा लभ्यते। तत्र फलव्यापारयोः धातुलभ्यत्वात् न तिङः तदंशे, नाम फलांशे वा व्यापारांशे वा न शक्तिः। अन्यलभ्यत्वात्, फलं व्यापारश्च अन्यलभ्यः। अतः केवलम् आश्रयांशे तिङः शक्तिः। आश्रयश्च कीदृशः, शक्यतावच्छेदकं च आश्रयत्वम्। शक्तिः पदपदार्थयोः सम्बन्धः। तिङ् शक्तं, कस्मिन् अर्थे, आश्रयार्थे तिङ् प्रत्ययः शक्तः, आश्रयः शक्यः। शक्यः, शक्तिः, शक्तं. So the difference between three words should always be remembered very clearly. Shakti is the sambandha, padapadarthayo sambandha. Shaktam padam, shakyah arthah. Atra tingaha आश्रयस्य च सम्बन्धः शक्तिः। तत्र तिङ् शक्तं, कस्मिन् अर्थे, आश्रयार्थे
तिङ् शक्तं तिङ् प्रत्ययः शब्दः अतः शक्तः शक्यार्थः कः आश्रयः तत्र शक्यतावच्छेदकं what is the attribute which defines the shakyartha is ashrayatvam yatra the shakyatavachedaka is always the property defined by the tva so yatha yadi go shabdasya shakyatavachedakam bhavati gotvam एवं अश्वस्य अश्वत्वं घटस्य घटत्वम् अत्र तु आश्रयत्वं शक्यतावच्छेदकम् आश्रयत्वं तच्च कीदृशं तत्तत् शक्ति विशेष रूपम् अर्थात् आश्रये शक्तिः आश्रयत्वं शक्यतावच्छेदकम् आश्रयत्वं नाम किं कर्तृत्वम् अथवा कर्मत्वं तत्तत् शक्ति विशेष रूपम् अर्थात् यत्र कर्तुः आश्रयः यत्र व्यापारस्य आश्रयः तत्र कर्तृत्वं शक्यतावच्छेदकं भवति यत्र फलस्य आश्रयः तत्र कर्मत्वं शक्यतावच्छेदकं भवति इति सुबर्थनिर्णये वक्ष्यते अग्रे धात्वर्थनिर्णयं समाप्य सुबर्थनिर्णये सुप्रत्ययानां प्रातिपदिकानां च अर्थाः विचार्यन्ते तत्र उच्यते इति तत्र आश्रयत्वं कर्तृत्वम् अथवा कर्मत्वम् ननु अनयोः आख्यातार्थत्वे किं मानम् so the discussion or the debate with other darshanas begins here अनयोः नाम कर्तृकर्मणोः आख्यातार्थत्वे तिङर्थत्वे किं मानं किं प्रमाणं how do you say that karta or karma is expressed by the ting pratyaya अनयोः कर्तृकर्मणोः आख्यातार्थत्वे नाम तिङर्थत्वे किं मानं किं प्रमाणम् इति प्रश्नः what is the proof to say that the karta or karma are expressed by thing because you remember all three darshanas differ in that point नैयायिक दर्शने प्रथमान्त पदात् कर्तृकर्मणोः प्रतीतिः मीमांसा दर्शने आक्षेपात् लक्षणया वा प्रतीतिः वैयाकरण दर्शने तु तिङा उच्यते इति मतत्रयमस्ति अतः अत्र तत्पृच्छ्यते प्रतीतेः लक्षणया आक्षेपात् प्रथमान्तपदाद् वा सम्भवात् इति चेत् okay so this is the first part of the argument प्रतीतिः तत्र पचति इत्युक्ते तत्र कर्तुः प्रतीतिः भवति इत्यत्र भेदः नास्ति everybody agrees that when you say pachati the karta is known कर्तुः ज्ञानं भवति किन्तु तद्ज्ञानं शक्त्या साक्षात् तिङ् प्रत्ययेन ज्ञायते वा आक्षेपाल्लक्षणया वा ज्ञायते वा प्रथमान्तपदात् ज्ञायते वा इत्यत्र मतभेदः कर्ता ज्ञायते इत्यत्र मतभेदः नास्ति ज्ञायते एव तत्तु अनुभवसिद्धं किन्तु कथं ज्ञायते इति प्रश्नः अतः प्रतीतेः कस्य कर्तृप्रतीतेः लक्षणया आक्षेपात् प्रथमान्तपदात् वा सम्भवात् so the karta can be known either through lakshana or through akshepa or through the prathamanta word so why are you insistent that it should be through the ting pratyayenaiva karta uchyate ityatra kim pramanam iti darshanantariya purvapakshah okay so trayah purvapakshah yugapat atra uchyante lakshanaya labhyate iti kechana vadanti आक्षेपाल् लभ्यते इति केचन वदन्ति प्रथमान्तपदात् इति अन्ये वदन्ति त्रयाणामपि समाहारः अत्र दृश्यते प्रतीतेः नाम कर्त्रादिप्रतीतेः सम्भवः अस्ति यतोहि अनन्यलभ्यशब्दार्थः इत्युक्तं यदि अन्यस्मात् न लभ्यते तदैव अस्य तिङ् शब्दस्य तत्र शक्तिः इति स्वीकर्तुं शक्यते किन्तु अन्यस्मात् लभ्यते इति अन्येषु दर्शनेषु उच्यते तत्र तिङाम् आश्रयवाचकत्व साधनं नाम कर्तृकर्मणि तिङ्वाच्ये इति साधने बहवः वादाः उच्यन्ते स्टार्टिंग फ्रॉम हियर कौण्डभट्ट presents a series of arguments to prove that the thing expresses karta and karma okay so tatra किं किं केन किमुच्यते इति वादरूपेण इव पश्यामः so this is just a representation so the first argument the number refers to I mean it is just to keep track of the series
वैयाकरणाः आदौ किं वदन्ति? येन शब्देन यस्य अर्थस्य प्रतीतिः भवति स शब्दः तस्य वाचकः। यथा अश्वः इति पदं यत्र उच्चार्यते तत्र अश्वपदार्थस्य प्रतीतिः भवति, अतः अश्वशब्दः अश्वपदार्थस्य वाचकः इति अनुभवसिद्धम्। एवं पचति देवदत्तः इति यत्र प्रयोगः क्रियते तत्र कर्तुः प्रतीतिः अस्ति। पचन्ति इति चेत् एवम् अन्वयेन ज्ञायते। एवं पच्यते इत्युक्ते ओदनः इति कर्मणः प्रतीतिः भवति। यत्र पचति देवदत्तः इति पचति इति प्रयोगः तत्र कर्तृप्रतीतिः अनुभवसिद्धा। एवं पच्यते इति प्रयोगे कर्मणः प्रतीतिः अपि अनुभवसिद्धा। तथा सति तिङ् द्वारा कर्तृकर्मणोः प्रतीतिः भवत्येव किल इति प्रथमः वादः। अतः कर्तृकर्मणि तिङ्वाच्ये अर्थात् तिङः कर्तरि कर्मणि च शक्तिः इति वैयाकरणानां प्रथमः वादः। तस्य उत्तरत्वेन किं वदन्ति मीमांसकाः? तत्र यथा मया उक्तं त्रेधा पूर्वपक्षः क्रियते। So there are three arguments in answer to this. So मीमांसकेषु परस्परं पक्षद्वयं विद्यते, भाट्टाः प्राभाकराः इति। प्रभाकरमिश्राणाम् अनुयायिनः प्राभाकराः, कुमारिलभट्टानाम् अनुयायिनः भाट्टाः इति परस्परं भेदः अस्ति. So when we say, even when we say Mimamsa is not one. So they themselves have their own clashes. So tatra bhattaah Mimamsakeshu kechana vadanti. Kim vadanti? Tinga kartrakarmanoh pratitihi bhavati iti satyam. Tattu bhavatyeva. Kintu sa pratitihi shaktim vina api sadhayitum shakyate. Tingaha kartrakarmanoh shaktihi iti vaktavyam nasti. शक्तिं विना अपि साधयितुं शक्यते। कथं? तिङः भावनायां शक्तिः। तिङ् प्रत्ययेन किमुच्यते? भावना अथवा व्यापारः उच्यते। भावनाश्रयः कर्ता, तत्र लक्षणा स्वीक्रियताम्। अतः शक्त्या भावनायाः प्रतीतिः, लक्षणया लक्ष्यार्थः, न तु साक्षात् तिङ् प्रत्ययस्य अर्थः। यथा गङ्गायां घोषः इत्युक्ते गङ्गापदस्य शक्यार्थः प्रवाहः, किन्तु प्रवासाश्रयः तीरं, तीरपदं लक्ष्यार्थः। एकस्यैव पदस्य अर्थद्वयं भवितुम् अर्हति। शक्यार्थः लक्ष्यार्थः, शक्यसम्बन्धो लक्षणा इति लक्षणायाः सामान्यः नियमः। अतः तिङ् प्रत्ययस्य शक्तिः भावनायामेव, साक्षात् शक्यत्वेन भावना प्रतीयते। भावनाश्रयः अथवा व्यापाराश्रयः कर्ता तु लक्षणया लभ्यते इति तेषां मतम्। एवञ्च लक्षणया कर्तृप्रतीतौ सिद्धायां शक्तिकल्पना मास्तु इति तेषां मतम्। अत्र कश्चन प्रश्नः अस्ति। कुत्र गतः प्रश्नः? अनन्यलभ्यशब्दार्थः इत्यत्र न्यायस्य, व्हाट इज द रेफरेंस फॉर न्याय? स च शब्दार्थः अनन्यलभ्यः। सर्वैः तत् स्वीक्रियते एव। अनन्यलभ्यः शब्दार्थः इति नियमः सर्वैः स्वीक्रियते। अन्येन लभ्यते वा न वा इत्यत्रैव सन्देहः। नैयायिकानां मते प्रथमान्तपदात् कर्ता लभ्यते, अतः तिङः तत्र शक्तिः नास्ति। वैयाकरणास्तु तिङा कर्ता लभ्यते, अतः प्रथमान्तपदस्य तत्र शक्तिः नास्ति इति परस्परं विवादः। सर्वैस्तु सः अंशः स्वीक्रियते एव अनन्यलभ्यशब्दार्थः इति। अत एव अन्येन लभ्यते वा न वा इति विवादः। अन्येन लभ्यते इति ते वदन्ति, लक्षणया लभ्यते, अर्थात् शक्त्यर्थ शक्तिकल्पनां विना लक्ष्यार्थः कर्ता, न तु शक्यार्थः इति भाट्टमीमांसकानां मतम्। भावनायां शक्तिः, भावनाश्रये कर्तरि लक्षणा। Does it mean that they are using a twofold argument to obtain the karta? First one to get bhavana, and the second, yes, not a twofold argument, it is a two-step derivation of meaning. Everywhere, whenever they use lakshana, it is always two-step. Okay, whenever we say when we say something like manavakaha simhaha, when you say this boy is a lion,
there the simha does not mean a lion. He does not actually have a mane or claws or whatever. That is not the artha which is intended. Simha shabdasya shakyarthaha simhaha. Simha sadrishaha iti lakshyarthaha viryena. So always a lakshyartha is something which is related to the shakyartha through something. Okay. So lakshana is always a two-step process. Always you have something which is directly the meaning and something else related to it is the lakshyartha. Yes, so that itself is the argument which they later say Shaktidvaya Kalpane or Vrittidvaya Kalpane Gauravam. So they are using two vrittis. One is the Shakti and the other is the Lakshana. Shakti to obtain Bhavana and Lakshana to obtain Karta through the same Pratyaya. Okay. Why they do it? See, always that is the thing. So they have one Siddhanta in their mind. That is the Bhavana Mukhya Visheshakaha Shabda Bodhaha. How to arrive at it is, to that they have to do several things. Okay. So actually, unless we have the whole view of their argument, we cannot understand why they are driving the individual arguments. Okay. एवञ्च मीमांसकाः भाट्टाः किं वदन्ति तिङः भावनायां शक्तिः भावनाश्रये कर्तरि लक्षणा अतः तिङा कर्ता नोच्यते इति तेषां मतं. So that is the second argument is always a response to the first. Okay. प्राभाकरास्तु मीमांसकेषु प्राभाकराः इति कश्चन गणः ते किं वदन्ति आक्षेपात् कर्तुः प्रतीतिः इति वदन्ति. येन विना यदनुपपन्नं तत्तेन आक्षिप्यते. कः आक्षेपः? What is आक्षेप? येन विना, without something, यत् अनुपपन्नं, something cannot exist without something else, tat tena akshipyate. So there we have to assume the presence of the second thing. So as if you see the first thing, say for example dhumaha, vanhim vina dhumaha anupapannaha, ataha dhumena vanhihi akshipyate. So when you see smoke, you have to accept that there is fire, because without fire smoke cannot stay. Anupapannam iti. So tingaha bhavanayam shaktihi. Tanmate api ting pratyayasya bhavanayam shaktihi. Kintu te lakshana iti na vadanti. Bhavana kartaram vina anupapanna. So an action cannot exist without the ashraya. Ashrayam vina anupapanna. Ataha taya karta akshipyate. Akshepa balat kartuhu pratitihi iti prabhakaranam matam. Punaha आक्षेपात् कर्तृप्रतुयितौ सिद्धायां शक्तिकल्पना नावश्यकी. अतः तिङः भावनायामेव शक्तिः न तु कर्तरी इति तेषां मतं. मीमांसकानां द्वितीयः गणः. नैयायिकास्तु चैत्रः तण्डुलं पचति, चैत्रेण तण्डुलः पच्यते इत्यादौ कर्तृकर्मणि काभ्यां प्रतीयते. चैत्रः इति प्रथमान्तपदात् कर्ता प्रतीयते, तण्डुलः इति प्रथमान्तपदात् कर्म प्रतीयते. अतः तिङः कर्तृकर्मणोः शक्तिः न. प्रथमान्तपदादेव कर्तुः कर्मणश्च वाच्यत्वं भवति, न तु तिङा इति नैयायिकानां मतम्. एवं वैयाकरणानां प्रथमः वादः तिङः कर्तृकर्मणोः शक्तिः इति. तत्तु त्रेधा भिन्नैः पक्षीयैः निराक्रियते, नास्ति इति. तस्य निराकरणं पुनः अत्र कर्तव्यम्. अत एव प्रश्नः किम् आसीत्? अनयोः आख्यातार्थत्वे किं मानं, किं प्रमाणं? कर्तृकर्मणोः तिङ्वाचकत्वे किं प्रमाणम् इति चेत् अत्रोच्यते लह् कर्मणि च भावे च अकर्मकेभ्यः. मीमांसकानां भाट्टानाम् एकः, भाट्टमीमांसकानां प्राभाकरमीमांसकानां नैयायिकानाम् इति त्रयः पूर्वपक्षाः. नास्ति नास्ति, एकः एव. प्रथमान्तपदादेव कर्तृकर्मणोः प्रतीतिः इति सर्वे नैयायिकाः अङ्गीकुर्वन्ति. अत्रोच्यते लह् कर्मणि च भावे च अकर्मकेभ्यः इति सूत्रमेव मानम्. किं प्रमाणम् इति पृष्टं. सूत्रं प्रमाणम्. एतत्तु स्मर्तव्यं. यद्यपि वैयाकरणसिद्धान्ताः अन्यैः निराक्रियन्ते, सूत्रं कोऽपि न निराकरोति. पाणिनीयं सूत्रं सर्वेषां प्रमाणं.
न केवलं पाणिनीयं मीमांसायामपि यदि सूत्रकृत् किञ्चित् वदति तर्हि सूत्रं सर्वेषां प्रमाणं सूत्रस्य व्याख्यानं भिन्नरीत्या कुर्वन्ति किन्तु सूत्रं कोऽपि निराकर्तुं न शक्नोति अतः अत्र सूत्रमेव प्रमाणत्वेन उपन्यस्यते किं सूत्रं लः कर्मणि च भावे च अकर्मकेभ्यः लकारविधायकम् इदं सूत्रं लकारस्य अर्थप्रतिपादकं कर्तरि कृत् इति तृतीयाध्याये चतुर्थपादे कृत् प्रत्ययाः कर्त्रर्थे भवन्ति इति सामान्यतः नियमः तयोरेव कृत्यक्तखलर्थाः इत्यनेन केचन भावार्थकाः अपि सन्ति किन्तु सामान्यतः कृत् प्रत्ययाः कर्तर्यर्थे एव भवन्ति कर्तरि कृत् अग्रिमं सूत्रमस्ति भव्यगेय प्रवचनीय उपस्थानीय अजन्य अप्लाव्य आपात्या वा एते शब्दाः वा कर्तरि निपात्यन्ते अतः कर्तरि इति अनुवर्तते लः कर्मणि च भावे च अकर्मकेभ्यः इति अग्रिमं सूत्रम् तत्र वाक्यद्वयं कर्तरि इति अनुवर्तते लः कर्तरि कर्मणि च लकाराः सकर्मकेभ्यः कर्मणि कर्तरि च स्युः अकर्मकेभ्यः भावे कर्तरि च अत्र चकारात् कर्तरि इति अनुवर्तते वाक्यभेदः अस्ति अकर्मकेभ्यः भावे कर्तरि इति उक्तत्वात् परिशेषात् सकर्मकेभ्यः कर्मणि कर्तरि इति सूत्रार्थः लकाराः सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च स्युः अकर्मकेभ्यो धातुभ्यः भावे कर्तरि च अत एव यत्र अकर्मकः धातुः तत्र कर्तरि प्रयोगः भावे प्रयोगः यत्र धातुः सकर्मकः तत्र कर्तरि प्रयोगः कर्मणि प्रयोगः प्रयोगः इत्यस्य स एव अर्थः लकारः कर्तारम् अभिदधाति अथवा कर्म अभिदधाति भावः नाम व्यापारमेव अभिदधाति इति वा अर्थः एवं सूत्रात् साक्षात् उच्यते सूत्रेण लः कर्मणि च भावे च अकर्मकेभ्यः कर्तरि इति अनुवर्तते अतः कर्तरि कर्मणि लकाराः भवन्ति लकाराः भवन्ति इत्येव किल उच्यते तिङ् भवति इति तु नोच्यते बोधकतारूपां तिङादिशक्तिं तत् स्थानित्वेन कल्पिते लकारे प्रकल्प्य लकाराः कर्मणि कर्तरि च अनेन विधीयन्ते एतत् स्मर्तव्यं लकारः कदापि न श्रूयते प्रयोगे you will never hear any lakara I say pachati is lat lakara but where is the lakara in that you will never hear any lakara you take la that la is never heard why lasya iti adhikarena lakaram vidhaya jhatiti tiptasjhi iti sutrena lakarasya sthane tingadayah adeshatvena uchyante kutrapi प्रयोगे लकारस्य श्रवणं न भवति तर्हि लकाराः कल्पिताः so lakara is not something which exists really the pratyaya you can hear it pachati ityatra tip iti shruyate pachatah ityatra tas iti shruyate kintu lakarah kutrapi na shruyate tarhi lakarah kalpitah it's an imaginary concept it is not actually heard in prayoga kimartham kalpitah प्रक्रिया निर्वाहार्थं कल्पिताः लकाराः यतोहि लकारमाश्रित्यैव कस्मिन् लकारे किं कार्यं भवति इति लकारमाश्रित्यैव तिङ् प्रत्ययानां ते 18 तिङ् प्रत्ययाः लट्लकारेऽपि तयेव लङ्लकारेऽपि तयेव लृटि अपि तयेव किन्तु रूपास्तु भिद्यन्ते तत्र कथं तत्र भेदः वक्तव्यः लकारमाश्रित्यैव वक्तव्यः it is the same 18 thing pratyayas but you generate the forms in 10 different lakaras using the same pratyayas so how do we do that by creating an imaginary concept called the lakara so even though you never hear the lakara prakriya nirvahartham kalpitaah lakaraah na kadachit prayoge shruyante atah arthabodhakatvam api nasti arthabodhakatvam kasya bhavati yaha shabdah shruyate तस्य अर्थबोधकत्वं भवति यस्तु नास्त्येव प्रयोगे तस्य अर्थबोधकत्वमपि नास्ति तर्हि किमर्थं कर्तरि कर्मणि इत्युच्यते पाणिनीयक्रमः एषः तृतीये अध्याये चतुर्थपादे 77तमं सूत्रं लस्य नाम लकारस्य स्थाने तिप्तस्झि इति अग्रिमेन सूत्रेण साक्षात् आदेशाः उच्यन्ते वस्तुतः कर्तृकर्मणोः बोधकाः तिङ् प्रत्ययाः एव the actual
particles which we hear in prayoga is the ting pratyayas. Therefore, it is the ting pratyayas which express the meaning of karta and karma. Tingshu vidyamana shaktihi tat sthanitvena kalpiteshu lakareshvapi anena sutrena aropyate. Okay, so the bodhakata shakti, the power of expressing a meaning, exists only in the adesha. It is not only here. Atraiva iti na sarvatra yatra yatra sthani adeshaha ityasti yaha antimaha adeshaha saeva shruyate tasyaiva arthabodhakatvam bhavati. Kintu स्थानिनां सः अर्थः अस्ति इति आरोपः अस्माभिः क्रियते. स्थानिनी सर्वदा अर्थस्य आरोपः. यतोहि स्थानी नास्ति, तस्य अर्थोऽपि नास्ति. Everywhere. So Vyakarana is actually an imaginary prakriya. So whatever is a sthani is never heard. So it is also does not carry any meaning of its own. The final meaning of the adesha is imposed backwards into the sthani. Ataha तिंक्षु या शक्तिः अस्ति सा एव शक्तिः स्थानित्वेन कल्पितेषु लकारेषु आरोप्यते. अतः यद्यपि लकाराः कर्तरी कर्मणि इति बोधिताः तथापि तिङः एव तत्र शक्तिः न तु लकारस्य. प्रक्रिया काल्पनिकी. अत एव वस्तुतः वयं प्रक्रियादृष्ट्या आदौ लकारं कुर्मः अनन्तरं तिङ्. किन्तु वस्तुतः प्रयोगे तिङेव अस्ति. ततः पूर्वं यदस्ति तत् सर्वमपि काल्पनिकमेव. अतः कल्पितेषु लकारेष्वपि एतशः आरोपः क्रियते. न केवलम् अत्र सुप् प्रत्ययेषु अपि तथैव. नकार विसर्गादिनिष्ठां कर्मकरणादि बोधकता शक्तिमादाय शसादि विधानवत्. सुप्रत्ययेषु अपि ये प्रत्ययाः श्रूयन्ते ते काल्पनिकाः एव प्रत्ययाः. यथा रामान् इति द्वितीया विभक्तिः. अत्र एतत् कर्म कथं ज्ञायते? नकारेण ज्ञायते. वस्तुतः नकारः एव तत्र कर्मत्वस्य बोधकः. रामैः इति यः अस्ति ऐकारः विसर्गः तेनैव करणत्वं बोध्यते. सो द एक्चुअल प्रयोगे नकार विसर्गादिनिष्ठां कर्मकरणादि बोधकता शक्तिं. कर्मणः बोधकता शक्तिः कुत्र अस्ति? नकारे अस्ति. एवं करणबोधकत्वं कुत्र अस्ति? विसर्गादिषु अस्ति. किन्तु अस्माभिः किमुच्यते? विभक्त्या कर्मकरणादिकं बोध्यते इत्यतः किमुच्यते? कर्मणि द्वितीया इति द्वितीया विभक्तिः. अम् औट् शस् इति प्रत्ययाः विधीयन्ते. वस्तुतः शस् न श्रूयते. कर्मणि शस् प्रत्ययः इति कथम्? आरोपेण. आदेशे नकारे याः कर्मत्वबोधकशक्तिः सा शक्तिः एव शस् प्रत्यये आरोप्यते. एवं विसर्गे या करणत्वबोधकशक्तिः सा एव स्थानीभूते भिस् प्रत्यये आरोप्यते. So this is accepted by everybody. यद्यपि तिङन्तेषु अङ्गीकुर्वन्ति वा न वा अत्र तु सर्वैः अङ्गीकर्तव्यमेव. It has to be accepted by everybody because the sthanyadesha bhava always means you are imagining something which is not there. All sthanis are imaginary because you will not hear them. It is only the adesha which is real. All sthanis are imaginary. Kintu vyakarane sthaninam eva arthanirdeshah kriyate na tu adeshanam. Katham iti chete adeshe ya shaktihi sa eva shaktihi sthanini aropyate. Ataha atrapi प्रयोगे नकार विसर्गादिभिः एव कर्म वा करणं वा उच्यते. किन्तु सा शक्तिः प्रक्रिया निर्वाहार्थं कल्पितेषु प्रत्ययेषु आरोप्यते. एवमेव अत्रापि तिङामेव कर्तृकर्मणोः शक्तिः स्थानीभूतेषु लकारेषु सा शक्तिः आरोप्यते. आरोप्य सूत्रकारेण उच्यते लह्कर्मणि च भावे च इति. अतः तिङां कर्तरि कर्मणि च शक्तिः अङ्गीकर्तव्या इति Vayakarananam uttaram. So this is 3. The first argument was one where Vayakaranaha vadanti yasya pratyayasya yasya padasya shravane yasya arthasya pratitihi satasya vachakaha. Ataha tingantasya shravane kartuhu karmanascha pratitihi bhavati. Ataha ting pratyayaha tesham vachakaha iti Vayakarananam prathamaha vadaha. Taduttarena trayaha vadaha uktaha भिन्नैः गणैः
भाट्टमीमांसकैरुच्यते प्रतीतिः भवति किन्तु शक्त्या न तिङः भावनायां शक्तिः भावनाश्रये कर्तरि लक्षण अतः लक्ष्यार्थत्वेनैव कर्तृकर्मणोः प्रतीतिः न तु शक्यार्थत्वेन इति केचन वदन्ति तिङः भावनायां शक्तिः भावना कर्तारं विना अनुपपन्ना इत्यतः कर्ता आक्षिप्यते अतः आक्षेपात् कर्तुः प्रतीतिः न तु शक्त्या इति प्राभाकराः वदन्ति प्रथमान्तपदादेव कर्तृकर्मणोः प्रतीतिः भवति न तु तिङन्तेन अतः तिङः शक्तिः नास्ति इति त्रेधा निराकरणं कुर्वन्ति अन्यदर्शन अनुयायिनः किन्तु तत्र सूत्रप्रामाण्यं प्रदर्श्यते इदानीं वैयाकरणेन लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण सूत्रकारः स्पष्टं ब्रवीति लकाराः कर्मणि कर्तरि च स्युः इति आदेशभूतेषु तिङ्षु या शक्तिः कर्तृकर्म बोधकता शक्तिः तत् स्थानिभूतेषु लकारेषु आरोपिता अन्यत्रापि स्थान्यादेशभावेषु इयं रीतिः सर्वैरङ्गीक्रियते अतः अत्रापि अङ्गीकर्तव्यमेव अतः इत्थञ्च सूत्रप्रामाण्यात् तिङां कर्तृकर्मणोः शक्तिः अङ्गीकार्या इति वैयाकरणानां वादः तस्य उत्तररूपेण किमुच्यते न च सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे तथा च कर्तृत्वं कृतिः कर्मत्वं च फलमेवार्थः अस्तु इति शङ्क्यम् यथा गतवर्गे उक्तं न च इति पूर्वपक्षारम्भः तस्य अन्वयः अङ्क्ते भवति अतः सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे तथा च कर्तृत्वं कृतिः कर्मत्वं च फलमेवार्थो अस्तु इति न शङ्क्यम् इति अन्वयः so the अन्वय of न च is always to the end so this is not right इत्येव अर्थः so अयं पूर्वपक्षः इदानीं नैयायिकानां भवति वैयाकरणैः तदेव नैयायिकाः वदन्ति नैयायिकाः एवं वदन्ति अस्माभिः वैयाकरणैः सूत्रप्रामाण्यं प्रदर्शितं सूत्रेण उच्यते कर्मणि कर्तरि इति अतः तिङां कर्तृकर्मणो शक्तिः इति वैयाकरणैः उच्यते तस्य उत्तरत्वेन नैयायिकाः वदन्ति द्व्येकयोर्द्विवचनैकवचने इति सूत्रमस्ति द्वि एकयोः द्विवचन एकवचने तत्र द्विशब्दस्य द्वित्वम् इत्यर्थः अङ्गीक्रियते एवं एकशब्दस्य च एकत्वम् इत्यर्थः अङ्गीक्रियते किमर्थं द्व्येकयोः इत्यत्र द्विवचनप्रत्ययः द्वि एकयोः the end there is a dvivachana pratyaya dvi is one and eka is one but dvi is actually two and eka is one so together there is three so vastutah tatra bahuvachana pratyayah bhavet किन्तु एकवचन द्विवचन प्रत्ययः उपयुक्तः अतः किं वदन्ति द्विशब्दस्य द्वौ इति अर्थः न किन्तु द्वित्वं the property of two which is one I mean the द्वित्वम् इति एक एव पदार्थः एवं एकशब्दस्य च एकत्वम् इत्यर्थः अतः द्वित्वे एकत्वे च विवक्षिते द्विवचनैकवचनप्रत्ययौ भवतः इति सूत्रार्थः वैयाकरणैरेव उच्यते द्विशब्दस्य द्वित्वम् these are all subtle differences which are to be noted when you are saying dvau it refers to a dharmi two what either two eggs or two trees or two birds sankheyah ityuchyate dharmi something which possesses the attribute of two whereas dvitva is a dharma so dharmi and dharma so here even though the sutra says dvyekayoho we are interpreting it as a dharma that is dvitvam ekatvam the property of two-ness dvitvam or the property of oneness ekatvam dvitve ekatve द्विवचन एकवचन प्रत्यये प्रत्ययौ भवतः इति सूत्रार्थः इति उच्यते तथैव अत्रापि लः कर्मणि इति सूत्रे कर्तरि इत्युच्यते तत्र कर्तृत्वम् इति स्वीकुर्मः एवं कर्मणि इत्युच्यते कर्मत्वं स्वीकुर्मः अर्थात् धर्मि परकत्वेन कर्ता कर्म च धर्मिणौ सो धर्मि परकत्वेन व्याख्यानं मास्तु धर्म परकत्वेन व्याख्यानं कुर्मः अर्थात् कर्तरि इत्युक्ते कर्तृत्वे कर्मत्वे
च लकाराः भवन्ति इति यदि अङ्गीक्रियते तदा किं भवति? कर्तृत्वं नाम किं? कृतिः. द अट्रिब्यूट ऑफ कर्तृत्व इज कृति, कर्मत्वं नाम फलं. तदेव भवतु, कृतिः एव तिङर्थः न तु कर्ता इति नैयायिकानां मतम्. यथा भवन्तः द्व्येकयो द्विवचनैकवचने इति सूत्रे द्विशब्दस्य द्वित्वम् एकशब्दस्य एकत्वम् इत्यर्थं कुर्वन्ति, एवम् अत्रापि कर्तरि इत्यस्य कर्तृत्वं, कर्मणि इत्यस्य कर्मत्वम् इत्यर्थं स्वीकुर्वन्तु. तथा च कर्तृत्वं नाम कृतिः, कर्मत्वं च फलम्. अत्रैव शक्तिः भवतु, कर्तृकर्मणोः शक्तिः इति मास्तु. एवञ्च कृतिः फलं च तिङ् प्रत्ययार्थः इति सिद्ध्यति इति नैयायिकानां पूर्वपक्षः. अतः तिङः कर्तृकर्मणोः शक्तिः नास्ति. सूत्रप्रामाण्ये प्रदर्शिते अपि तेन तिङ् प्रत्ययस्य कर्तृकर्मणोः शक्तिः इति वक्तुं न शक्यते इति पुनः पूर्वपक्षः. Are we clear or getting confused? Always in a shastra it is not one question, one answer. It is always a series of arguments and answers. Okay, it is like a tennis rally. You have to keep following the ball, how it falls. Each one tries to hit it to the other's court. So where it falls out or he cannot hit it, that is where the argument ends. Okay, so it is always needs to be followed as a series. Okay, so now we have reached the step 4, that is 2 shots each. Okay. So agre katham pravartate iti agrima kakshayam pashyamah. Sandehah? Any doubts? தர்மி தர்மஹ விஷயம் கொஞ்சம் ஒரு தடவை சொல்றீங்களா? கொஞ்சம் புரியல. धर्मः इति it's an attribute. Yatha idanim krishnatvam, blackness, the color of being black or white or any property is called dharmaha. It could even be action. Dharmi, dharmaha asya asti iti dharmi. So you know dharma cannot exist independently. For example, blackness, it cannot exist without a dravya, either guna or kriya. That is what we call by dharma. Guna kriyayoho swatantriyena, you cannot show the property of blackness by itself. Either it has to be a black computer or a black phone or black hair. It is always associated with the dharmi. Okay, even though blackness, krishnatvam gunaha, kintu dharminam vina na tishtati. Okay, so dharma is the attribute, dharmi is an object, a dravya which possesses the attribute. So for example, in this case, vyapara or action is an attribute, but it will always, you can see vyapara only with a karta. That is, without a karta you cannot see, it will not exist. Okay, so karta dharmi, he possesses the property of vyapara. Okay, so kartrutvam dharmaha, karta dharmi. Yatha krishnatvam dharmaha, krishnaha ashvaha va yatkimapi va saha dharmi ityuchyate. So are you interpreting something like, say, in this way, when I say kartari, so karta is dharmi, but if you interpret as kartrutva, it is a dharma, the attribute which is vyapara. Avagatam? Avagatam. Namaste ji. When we say swatantraha karta, that means he is not dependent on anything, right? Swatantriyam bahudha vyakhyayate. Swatantrah karta ityatra swatantriyam nama kim ityatra, there are several ways in which swatantra is interpreted. So why is this, I mean, what is this question leading to? No, when we talk about palashrayam, kartra ashrayam, that means that karta leans on something, right? No. I mean, see, it's not that kind of leaning. It means kartrashrayaha vyaparaha means vyapara is present in the karta.
It does not mean the karta is dependent on the vyapara. Actually, karta is the adhara and vyapara is the adheya. So, kartrashrayaha vyaparaha means a vyapara which is present in the karta. That's all. So vyapara leans on karta, but karta There is doesn't lean on. no. There is no such this thing on. I mean, in this case, it does not give you any such interpretation on who is leaning on what. Okay, even when we say vyaparaha pradhanam, still karta is swatantra. The vyapara cannot exist on its own without the karta. But what we say when we say pradhana, it means it is the vyapara which is what to say, which is understood as the main qualificant in the main visheshya in the vakya. That is what it means. The pradhanya does not here, it is not a pradhanya of, I mean, who is important, like say, the pradhanya, if you say rajyaha purushaha, just an example, when you are saying rajyaha purushaha or rajyaha dasaha, rajadasaha, we say dasaha pradhanaha natu raja. So what is pradhanya there? It does not mean the king is or the servant is more important than the king in the worldly sense. It means in that word, the meaning when you say ekaha rajadasaha or rajadasaha gacchati, it means that the dasa gets related to gacchati and not the raja. The raja will not go, the dasa will go. So that is the pradhanya and not that dasa is more important than the raja. So similarly here, when we are saying vyaparaha pradhanam, it does not mean vyapara is more important than the karta or that it can exist without or that the karta is dependent on vyapara. It just means vyapara is expressed as the main visheshya in the sentence and everything else is related to it as visheshana. That is all. It is not the, you know, the laukika pradhanya which we are talking about here. And when you talk about padashakti or the shakyam, etc., then adesha, all the adeshas, many of them, like karmani cha bhavecha, then it looks as if it is imaginary. Does it mean it doesn't have that shakti or it has the shakti? Which one? When we say la, lat, lit, lut, la, that la has no meaning except in the sutras. Yeah, see, meaning can exist only for that which is used. You will never hear lakara. So you obviously does not, I mean, when the shabda itself does not exist, where is the question of it having an artha? Lakara itself does not exist. It's a fact. Prayoge lakaraha kutrapi na shruyate. So there is nothing called lakara which is heard ever. So there is no question of it having a meaning. Okay. Thanks. Yeah. There's one more question. Is it possible to express the main principles in English? Well, I don't know if it is possible. Even if it was, I wouldn't do it. See, I mean, say English has its own technical terms. I mean, what is the exact technical term for karta or karma? If I have to translate, say, karta as agent or the karma as object, again, there are several, the language itself, see, always when you're talking about Shastrartha, the language itself has its limitations. When I say object, does it mean object as a padartha or does it mean object as karma? I cannot explain again in English if I use the word object. I cannot explain, okay, I'm referring to padartha or am I referring to karma? So instead, if we understand it through the words karma or padartha, it is easier because they are the words which are used in the Shastra Grantha. So that is why at this level, even though I am trying to use English wherever there might be, you know, a bit of difficulty in understanding, I would prefer not to use the Paribhashika Padas in English because again it multiplies confusion both for me. That is also my limitation probably, that I do not know that much of technical writing in English to be able to accurately translate. Because I mean, I could
tell something in approximation, but that might not bring out the exact meaning of what the text is trying to say. Okay. So if you don't understand, please let me know. I will definitely try to explain in English, but generally we'll stick to Samskrita and maybe simpler Samskrita to understand, because that will avoid having to know multiple terms for the same thing. Any other questions? कारिकाः पठित्वा समापयामः। फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः। फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम्। फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः। व्यापारे शप्ष्णमाद्यास्तो द्योतयन्त्याश्रयान्वयम्। उत्सर्गोऽयं कर्म कर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम्। व्यापारो भावना सैवोत्पादना सैव च क्रिया। कृञो कर्म कथापत्तेर्न हि यत्नोऽर्थ इष्यते किन्तु उत्पादनमेवातः कर्मवत् स्याद्यगाद्यपि। कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव। निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः। तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौ तिङाम्। पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि। किञ्च क्रियावाचकतां विना धातुत्वमेव न। सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम्। धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता। अन्योन्य संशय स्पष्टस्तस्मादस्तु यथाकरम्। अस्त्यादावपि धर्म्यंशे भाव्येस्त्येव हि भावना। अन्यत्राशेषभावात्तु सा तथा न प्रकाशते। फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः। साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना। सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः। धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनै। तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयम्। साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्। यदि पक्षेऽपि वत्यर्थः कारकञ्चनयादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना। अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। कृत्वोऽर्थाः त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित्। अतिप्रसंगो नोद्भाव्यो अभिधानस्य समाश्रयात्। भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनम्। साधुत्वं तदभावेऽपि बोधो नेह निवार्यते। श्रीलक्ष्मीरमणं नौमि नौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते. So those who are preparing seriously for Bhushanasara, especially for the exams, please read the shlokas at least daily. So having the shlokas by heart will add a lot of weight to the answers. Okay, at least you write the shloka and write something about it, which is quite good for the exams. Next week, Tuesday and Thursday classes as of now. So if there is any change, I'll let you know. Okay, Tuesday, Thursday, 3:30 will be the classes.